This stotra is very powerful. If you chant this stotra with faith at least once daily, you will get amazing results. If you can't chant, at least listen to it daily. Hanumad Vadavanala Stotra is composed by Demon King Sri Vibhishana, that is Ravana's brother, in praise of Sri Hanumanji, admiring Hanumanji's great virtues and tremendous power. Hanumanji is requested to remove all the diseases, ill health, and all the troubles from our life and protect us from all sorts of fear, diffidence, and negative thoughts, negative vibes of Sri Shri Hanumat Vadavanalastutram, Shri Ganesha Yanamaha. अस्य श्री हनुमान् वडवानलस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीहनुमान् वड्वानलदेवतां रां बीजं ह्रीं शक्तिं सौं कीलकम् मम समस्तविघ्नदोषनिवारणार्थे सर्वशत्रुक्षयार्थे सकलराजकुलसम्मोहनार्थे मम समस्त रोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं च हनुमद् वडवानलस्तोत्र जपमहं करिष्ये मधुजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् त्मजं वानरयूथ मुख्यं श्रीरामदूतं शरणं प्रपद्ये ॐ रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रम सकलदिग्मण्डलयशोवितान् धवलीकृतजगत्त्रितय वज्रदेहरुद्रावतार लङ्कापुरी दहय उमार्गलमन्त्र उदधिबन्धन दशशिरकृतान्तक सीताश्वासन वायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकार सुग्रीवसायकार पर्वतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापग्रहवारण सर्वज्वरोच्छाटन, डाकिनी शाकिनी विध्वंसन ॐ रां ह्रीं ॐ नमो भगवते महावीरवीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वर एकाहिकज्वर ्याहिकज्वर त्राहिकज्वर चातुर्थिकज्वर सन्तापज्वर विषमज्वर तापज्वर माहेश्वर वैष्णवज्वराञ्छिन्दि छिन्दी यक्षब्रह्मराक्षसभूतप्रेतपिशाचान् उच्छाटय उच्छाटय स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीम्हानुमते ओं ह्रां ह्रीं ह्रृ रई ह्रौ ह्रह आा हा ओ सौहि ओम हम ओम हम ओम हम ओम हम ओम, हम ओम, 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 ओम नमो भगवते श्री महार हनुमते श्रवणचक्षुर्भूतानां शाकिनीडाकिनीनां विषमदुष्टानां सर्वविषं हर हर आकाशभुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय भेदय भेदय स्वाहा ॐ रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सर्वग्रहोच्छाटन परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरस्थूलगुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाशानन्तवासुकी तक्षक कर्कोटककालियान् का यक्षकुलजगत रात्रिञ्चर दिवाचर सर्वान् निर्विषं कुरु कुरु स्वाहा ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते राजभय चोरभय परमन्त्र परयन्त्र परतन्त्र परविद्यां छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्यां प्रकटय प्रकटय सर् सर्वारिष्टान्नाशय नाशय असाध्यं साधय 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 हुं फट् स्वाहा सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हुं फट् स्वाहा इति श्रीविभीषणकृतं श्रीहनुमद्वडवानलस्तोत्रं सम्पूर्णम् श्रीरामचन्द्रार्पणमस्तु